नमः संस्कृताय मित्राणि सम्प्रति वार्ताः श्रूयन्ताम्। निरन्तरं 45 घण्टावधिकं ध्यानयोगे श्रीनरेन्द्रमोदिः कन्याकुमारी प्रधानी श्रीनरेन्द्रमोदिः सप्तमस्तरस्य निर्वाचनप्रचारं समाप्य गुरुवासरे सायं कन्याकुमारी क्षेत्रं प्राप्नोत्। श्वेतवेष्टिं धृत्वा राङ्कवं धृतवान्। प्रधानी सुप्रसिद्धं भगवत्यालयं सन्दृश्य प्रार्थयत्। ततः विवेकानन्द शिलास्मारकम् आगत्य ध्यानस्थः अभवत्। स्वामी विवेकानन्दः यत्र ध्यानं कृतवान् तत्रैव ध्यानमण्डपे प्रधानी ध्यानस्य आरम्भम् अकरोत्। 30 दिनाङ्कतः 1 जून दिनाङ्कपर्यन्तं निरन्तरं 45 घण्टां यावत् ध्यानमग्नः भवति। नवदशोत्तर-द्विसहस्रतमे वर्षे लोकसभा निर्वाचन प्रचारं समाप्य प्रधानी उत्तराखण्डस्य केदारनाथ क्षेत्रे रुद्रगुहायां 17 घण्टाः यावत् ध्यानं कृतवान् आसीत्। प्रिय श्रोतारा, अग्रे सरा ईडी मुद्रित क्षिपणेः उड्डयनं नवदेहली देशस्य बाह्याकाशवलयं स्वायत्तवलयाय मुक्तकरणानन्तरम् अंतरिक्षवलये महत्तरा साधना संजाता। तृतीय डी मुद्रित सेमी क्रायोजेनिक इंजिन उपयुज्य अग्निबाण नामिका क्षिपणिः प्रयोगार्थम् उड्डायिता। एवं रीत्या तृतीय डिमुद्रित यन्त्रं क्षिपणि मध्ये उपयुज्य क्षिपणि उड्डयनम् एतत् विश्वे एव आद्यम्। इसरो अधीने विद्यमाने श्रीहरिकोटा केन्द्रे चेन्नई मूलीया अग्निकुल कास्मोस बाह्याकाश संस्था एतत् उड्डयनम् अकरोत्। अग्निकुल साधन विषये प्रधानी मोदी समग्रः देशः गर्वम् आवहति। एतद् विषये शुभाशयाः इति इसरो अध्यक्षोऽपि हर्षं प्राकटयत्। श्रोतार अग्रे युद्धाभ्यासः समाप्तः। बीजिंग चीना सैन्यं तैवान परितः प्रदेशेषु दिनद्वयस्य समराभ्यासं समापयत्। एतद्विषये अधिकृतं प्रकटनं न कृतं, परं चीना सैन्यस्य ईस्टर्न थिएटर कमांड इत्यस्य सामाजिकजाले एतद्विषये विवरणं वर्तते। दिनद्वयं भूनौका वायुक्षिपणिदलानि मिलित्वा तैवान प्रत्येकतावादिभ्यः तीव्र जागरां प्रादुः इति ज्ञायते। एकस्मिन् प्रदेशे आक्रमणं नाशकरण प्रक्रियाः च अभ्यासे अन्तर्गताः। एषः तैवान समीपे प्रवृत्तः बृहत् समराभ्यासः इति विश्लेषणं कृतम्। शुक्र शनिवासरयोः 62 युद्धविमानानि 27 नौदलस्य नौकाः तैवान परितः दृष्टाः आसन् इति तैवान रक्षणा सचिवालयः सूचयत्। 47 युद्धविमानानि तैवान जलसन्धेः मध्यरेखां तीर्त्वा तैवान देशस्य नैऋत्याग्नेय पूर्वभागान् प्राविशत्। तैवान स्वस्य भागः इति चीना देशः कथयन्नस्ति। तैवान देशस्य नूतनाध्यक्षः लै चिंग सद्यः अग्रे सरामः, पश्यामः, पठामः द्वितीये पुटे। युद्धाभ्यासः समाप्तः। चीनादेशस्य सार्वभौमत्वाधिकारं तिरस्करोत्। एतेन आक्रोशं प्राप्ता चीनादेशस्य सेना स्वसामर्थ्यस्य परीक्षाम् अकरोत्। अवश्ये सते सेनामुपयुज्य तैवान वशीकर्तुम् अस्माभिः शक्यते इति प्राक् सूचनां प्रादात्। श्रोतारा अग्रे सरामः। पुनरागमनस्य उत्सुकता। न्यूयॉर्क भीकरमार्गापघातेन व्रणितः भारत क्रिकेट समूहस्य प्रतिभाशाली क्रीडिता ऋषभ पंतः प्राप्तचेतनः पुनः क्रीडां प्रवेष्टुकामः उत्सुकतया वर्तते। व्रणात् पूर्णतया मुक्तः सः दैहिक सामर्थ्यं पुनः लब्ध्वा विश्वस्तरस्य लघुतम क्रिकेट क्रीडा कूटि क्रीडितुं भारतीय समूहे स्थानं लब्धवान् अस्ति।
अतः अन्तिमानाम् एकादशानां सूच्यामपि तेन स्थानं प्रायशः लभ्यते। अस्मिन् अवसरे हर्षं व्यक्तीकुर्वन् ऋषभपन्तः समूहे पुनरागमनं सह क्रीडित्रिभिः सह कालयापनं तु सन्तोषदायी एव। अहं तैः सह हास्य सम्भाषणेन कालं यापयन् अस्मि। भारतस्य समवस्त्रं धृत्वा क्रीडनम् एव विभिन्नम् अनुभवं ददाति। तादृश क्षणेभ्यः बहुकालपर्यन्तं दूरे आसम्। अत्युत्तम प्रदर्शनस्य विश्वासः मयि वर्तते। एषमः अमेरिका वेस्ट इण्डीस् देशयोः क्रीडाकूटं भविता। अमेरिका देशे क्रिकेट क्रीडायाः आयोजन विषयं वदन् पन्तः अत्र विश्वस्तरीय क्रीडाकूटस्य आयोजनेन अमेरिका देशे क्रिकेट क्रीडा इतोपि जनप्रिया भवति इति विश्वसिमि इति अभाणीत्। श्रोतारः अग्रे सरामः। नियन्त्रितम् आसीत् पंजाब त्वरा परिस्थितेः समये देशस्य संविधानमेव नियन्त्रितम् आसीत्। देशस्य संविधानमेव नियन्त्रितम् आसीत्। चतुरशीत्यधिकनवशतोत्तरसहस्रतमे वत्सरे सिख समुदायस्य जनानां कलह समये अपि संविधानस्य उपरि स्वप्रभावः केन्द्रसर्वकारेण दर्शितः। सर्वकारेण संविधानस्य विचारः न चिन्तितः एव तदा इति प्रधानी नरेन्द्र मोदी वागाक्रमणम् अकरोत्। पंजाब राज्यस्य होशियारपुरे निर्वाचन प्रचार समावेशम् उद्देश्य सः अभाषत। स्वभाषणे सः आरक्षणस्य, भ्रष्टाचारस्य, राममन्दिरस्य च विषयान् प्रास्तौत्। अधिकारे प्राप्ते भारतीय जनता पक्षः संविधानं नाशयिष्यतीति विपक्षस्य आरोपाय प्रतिकुर्वन् मोदी अब्रवीत्। स्ववाचमनुवर्तयन् सः इतः कतिपयदिनेभ्यः आरभ्य संविधानस्य संरक्षण विषये इंडिया मैत्रीकूटेन असकृत् भाष्यते। जनाः सदा तत्पक्षस्य वाचं शृण्वन्ति, परं तैः एव विपक्षजनैः त्वरा परिस्थितेः अवधौ संविधानं नियन्त्रितम् अवर्तत। गतेषु 10 वत्सरेषु वयं परिशिष्ट जाति परिशिष्ट वर्गयोः जनानाम् आरक्षणस्य व्यवस्थाम् अकुर्म। परम् आरक्षण विषये इंडिया मैत्रीकूटस्य उद्देश्यं तु अपायकारी एव अस्ति। धर्माधारेण देश विभजनस्य महत् षड्यन्त्रं क्रियमाणमस्ति इति अभणत्। अग्रे पश्यामः। महती वृष्टिः इम्फाल् रेमाक्षस्य चण्डमारुतस्य प्रभावेण मणिपुर राज्ये अतिवृष्टिः पतन्ति। अतः प्रवाह समदनि प्रवाह पीडितेभ्यः प्रदेशेभ्यः शतं सन्त्रस्ताः जनाः रक्षणदलीयैः सुरक्षितप्रदेशं प्रति नीताः सन्ति। इम्फाल नगरे यशस्वीतया रक्षणदलीयैः कार्यमकारे प्रवाहेन नियमानाः जनाः तैः रक्षिताः। अपायकारिषु पथ्यावाहनयुतेषु सन्निवेशेषु अपि निपुणतया कार्यक्षमतया च रक्षणकार्यं व्यधायि रक्षकाः सन्तस्तेभ्यः आहार पदार्थान् तदितर सामग्रीश्च दत्तवन्तः। महत्या वृष्ट्या धारापतनमपि बहुत्र अभवत्। प्रिय श्रोतारः अग्रे सरामः। वित्तकोशेषु दायित्वरहितं धनं मुम्बै भारतदेशस्य वित्तकोशेषु उत्तराधिकारिणः दायित्ववन्तः न सन्ति इति 8,70,213 इति कोटि सन्ति इति ज्ञायते। एतत् धनं सञ्चित विभागे भूत्वा कोऽपि एतद्विषये स्वामित्वं न प्रतिपादितवान्। भारतीय रिजर्व बैंक द्वारा प्रकाशित वृत्ते धननिवेशकानां शिक्षण जागृति निधे विषयोऽयं वर्तते। 23,200 वर्षे दायित्वरहितं धनं 62,225 कोटि आसीत्। तद् इदानीम् एकस्मिन् वर्षे एव 26% पर्यन्तं तन्नाम 16,000 जातं। 10 वर्षेभ्यः यः कोऽपि दायित्वाधिकं न मण्डयति चेत् तद्धनं निवेशकानां शिक्षा जागृति विभागं प्रति स्थानान्तरं भवति। श्रोतारः अग्रे
अन्तिमस्तरस्य मतदानं नवदेहली लोकसभायाः सप्तमस्तरस्य निर्वाचने मतदानम् अद्य प्रचलति। आहत्य 57 लोकसभास्थानेभ्यः 4,900 अभ्यर्थिनः सन्ति। सर्वे मतदातारः मतदानं कुर्वन्तु। 33 वर्षपूर्वं नरेन्द्र मोदी नवदेहले प्रधानी मोदी ध्यानार्थं कन्याकुमारी आगमने एव सः 33 वर्षपूर्वं कन्याकुमारीं प्रति आगतवान् आसीत् इति सामाजिक अन्तर्जाले प्रसृतं वर्तते। इदानीं प्रधानी यत्र ध्यानाय उपविष्टः तदेव स्थलमिदम्। 1999 वर्षस्य डिसेम्बर् 11 दिनाङ्के एतत् भावचित्रं स्वीकृतम्। तदा भारतीय जनता पक्षस्य नायकस्य डॉक्टर मुरली मनोहर जोशी नेतृत्वे राष्ट्रीय एकता यात्रा कृता आसीत्। तदा सामान्य कार्यकर्तृरूपेण विद्यमानः श्री नरेन्द्र मोदी एकता यात्रायां भागी आसीत्। मतदानं कृत्वा धन्यं मन्या भवेम। डॉक्टर विडे हेगड़े मैसूरो। मतदानं नाम संविधान दत्तोधिकारः। सर्वे मतदातारः प्रजाप्रभुत्वस्य संविधानस्य च रक्षितारः। मतदाता यो वा को वा भवतु, अधनो वा सधनो वा पुमान् वा स्त्री वा, सुशिक्षितो वा अशिक्षितो वा, मतमूल्यं समानम्। सर्वस्य मतदातुः एकमेव मतं तद् अर्हाय दत्तं सदुपयुक्तम् एव। अनर्हस्तगतं मोघमेव। सम्प्रति भारते लोकसभा निर्वाचनानि सम्पद्यमानानि सन्ति। आगामिनो जून मासस्य प्रथमदिने तानि समाप्तिं यान्ति। भारतम् अधिवसति कृष्णस्य जगतो बृहत्तमं प्रजाप्रभुत्वम्। एकैकोऽपि भारतवास्तव्यो मतदानं कृत्वा एतस्य प्रजाप्रभुत्वस्य रक्षको भवति। शासको यो वा को भवतु, मम को लाभः इति वदन्तो बहवो लभ्यन्ते। निर्वाचनदिने कार्यालयगमनं नास्त्येव, कर्मणो विरामः। तथापि बहवः उद्योगिनः कर्मकराश्च तं विरामं मतदानात् विरामं मत्वा गृहेषु तिष्ठन्ति। लोकसभा निर्वाचन नामनि महापर्वणि ये भागिनो भवन्ति मतदानम् अर्हाय अभ्यर्थिने कुर्वन्ति च त एव धन्याः। मतदानं नाम पवित्रं कर्म। तदिदानीं क्रय विक्रय रूपं सदा निष्ठं जातम्। मतदातारः प्रलोभन वशं वदा भूत्वा उत्पथं नीताः ते भविष्यत् भारतं निर्मातुम् अशक्ता भवन्ति। ये अभ्यर्थिनो दूरदर्शिनः विकसित भारत निर्मित सवश्च तेभ्यो दत्तम् एकैकं मतं भारत निर्माणशीला एव आचरत्। भारत निर्माणशीला इव आचरत्। सर्वेषु दानेषु मतदानं श्रेष्ठं तत्कृत्वा धन्यं मन्या भवेम। मतदानम् अकृतवन्तः अकुर्वाणाश्च पुनः चिन्तयन्तु। राष्ट्र निर्माण कर्मणि यत् सुखं तदेव सुखं नाम। श्रोतारः अग्रे सराम। गोलकास्त्र प्रयोगे यंत्र शुनकः विजयं शत्रूणाम् उपरि आक्रान्तुम् अत्याधुनिक क्षिपणिं युद्ध विमानं जलांतर्गामी नौकाः संयोज्य जगतो सर्वराष्ट्राणि अत्याधुनिकानि युद्धोपकरणानि अभिवर्धयन्ति उपयोगं कुर्वन्ति च वर्तन्ते। परं सर्वसन्दर्भेषु एतादृशानि बृहत् यन्त्रवस्तूनि उपयोक्तुं न शक्यते। अतः स्वावश्यकताः पूरयितुं चीना सैन्यं स्वयं गोलकास्त्राणाम् उपयोग सामर्थ्ययुतान् अत्याधुनिकान् यन्त्रशुनकान् अभ्यवर्धयत्। केभ्यश्चन दिनेभ्यः तैवान देशं परितः बृहत् प्रमाणयुतानां नौकानां
अभ्यास समारब्धावत् चीना सैन्यम् अस्मिन् समये स्वस्य यन्त्रशूनकम् उपयुज्य प्रदर्शनं प्रादात्। एतदृश्यं जागतिके सेनाबलै बृहत् सञ्चलनम् अनिर्मा। 15 केजी तः 50 केजी मितस्य भारयुतस्य यन्त्रशुनकाय विमा चतुर्प्रधान विस्तृत कोणयुक्त क्रमः योजितः। तेन सैव विद्युत्कोशः शक्तियोजना च वर्तते। एषः यन्त्रशुनकः पृष्ठतः पुरतः पार्श्वयोः यत्र कुत्रापि चलति सामान्यशुनक इव अवनतिं कर्तुम् उत्पतनं कर्तुं गमनमार्गे यः कोऽपि प्रतिरोध आगच्छति चेत् स्वयं स्वचलन वलनस्य निर्धारण सामर्थ्ययुतो वर्तते। एकदा विद्युत्पूरिते 2 घण्टातः 4 घण्टापर्यन्तं गोलकाक्रमणं कुर्यात्। पुस्तकं लेखितुं शक्नोमि। नवदेहली भारत क्रिकेट समूहस्य ख्यातनामा क्रीडिता विराट कोहली एषमः भारतीय क्रिकेट क्रीडाकूटे अत्युत्तमं प्रदर्शनं दत्त्वा प्रशंसाभाजनम् अभूत्। परं क्रीडाकूटात् पूर्वं तु तस्य प्रदर्शनं सम्यक् नासीत्। अतः बहवः प्रसिद्धाः क्रीडितारः अपि तम् अपमानयन् ऋणात्मक टीकां च कुर्वन्। परं कोहली टीकाविषये मनः अदत्त्वा क्रीडा प्रदर्शने लक्ष्यमदात् यशश्च आप्नोत् इति रॉयल चैलेंजर्स नामक क्रीडा समूहस्य क्रीडिता दिनेश कार्तिकः संदर्शने अवदत्। स्ववाचमनुवर्तयन् कार्तिकः अहं तु कोहलीं तस्य क्रीडा सामर्थ्यं च सम्यक् जानामि। तस्य विषये पुस्तकं लेखितुम् अपि समर्थोऽहम्। क्रीडाकूटस्यादौ भारतस्य भूतपूर्वः नायकः क्रिकेट लोकस्य दिग्गजः सुनील गावस्कर अपि कोहलेः प्रदर्शनविषये टीकां कुर्वन् आक्रोशत्। परं न्यूजीलैंड देशस्य सैमन डेलः कोहलीं टीकाः उपेक्षताम् इति सूचनां दत्त्वा प्रोत्साहत। सः नैजरीत्या कोहलीम् उदतेजयत्। अहमपि कोहलेः परतया सर्वदा तिष्ठासम्। तस्मात् स्वविरोधिनीनां टीकानां कारणेनैव कोहली महत् यशः अविन्दत। जनानां टीकां सर्वदा कोहली मिथ्यां चिकीर्षत्। सः न किमपि अन्यान् स्ववेदनां वदन् अन्तः एव ज्वलन् भवति। परमधुना तस्य समीपे यः कोऽपि स्थातुमपि नैव पार्यतीति प्राशंसत्। श्रोतारः, अद्यतनीयवार्ता अत्रैव समाप्यन्ते। सर्वाः वार्ताः अत्रैव समाप्यन्ते। मिलामः पुनः अभिनववार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। नमः संस्कृताय।